मूकपञ्चशती 71st श्लोकम् उपादिक्षद्रक्ष्यां तव चरणनामा गुरुरसौ मरालानां शृङ्गे मसृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पातोजं प्रतिधदति कामाक्षि कुतुकम् ददानै संसर्ग प्रकृतिमलिनै षट्पदकुलै द्विजादेशश्लाघा विधिषु विदधद्भिर्मुकुलतां रजो मिश्रै पद्मै नियतमपि कामाक्षि पदयो विरोधस्ते युक्तो विषयमशर वैरिप्रियतमे कवित्वष्टिमिष्टि करणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्त करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयो मुक्तिकरयो न कृष्णेभिषुज्यो स्नाकुलिततुलयो ताम्रतलयो निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोमीलन् नलिनमधयोरेव पदयोः स्वभावधन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति ददाते सदृशतां वने पूर्वस्ये च सततमवने किं तु जगतां परस्येतं वेद स्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदै सदैवानन्दध्रा विरचयति वाचं यमझलान् प्रकृत्या ते शोण च विरपि च कामाक्षि चरणो मनीषानैर्मल्यं कथमिव नृणां मांसलयते चलतृष्णावीचे परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्त परमशिव वामाक्षि परवान् तितिषु कामाक्षि प्रचुरतरकर्मां भुदिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्या प्रज्ञा सरिति दुरितग्रीष्मसमय प्रभावेन क्षीणे सति मम मनकेकिन शुचा त्वदीय कामाक्षि स्फुरितचरणाबोधमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणं चेतो भवनवलभे सीम्नि चरण प्रदीपे प्राकाश्यं ददति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघु दुष्कर्मलहरी विगुणन्ति शान्तिं शलभपरिवपाटीव भजते विराजन्ते शुक्ते नगकिरणमुक्ता मणितते निपत्पातोराशौ तरिरपि नराणां प्रणमतां त्वदीय कामाक्षि ध्रुवमललघुवन्निर्भवने मुनीनां ज्ञानाग्ने अरनिरयमङ्घ्रिर्विजयते समस्तैः संसेव्य सततमपि कामाक्षि विबुधै स्तुते गन्धर्वस्त्री सुललितविपञ्चीकलरवै भवत्या बिन्धाने भवगिरिकुलं जृम्भिततमो बलद्रोही मातश्चरणपुरहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् गणजाया पूर्णं शुचिमनिनृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरभिपदपद्मो
पद्मोदयकरं नमाम कामाक्ष्या चरणमधिकाश्चर्यकरणाम् कवीन्द्राणां नानाभणितिगुणचित्रीकृतवच प्रपञ्चव्यापार प्रकटनकलाकौशलविधि अधः कुर्वन्नब्धं सनकभृगु मुख्यैर्मुनिजनैः नमस्य कामाक्ष्या चरणपरमेष्टि विजयते भवत्या कामाक्षी स्फुरितपदपङ्केरुहभवां परागाणां परिहृतकलङ्कव्यतिकरै नतानामामृष्टे हृदयमुकुरे निर्मलरुचे प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपयुक्तां परिभवे विदेशे वासे वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिष शमित मम ताबन्धतमस यतन्ते कामाक्षी प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजना जडानामप्यम्ब स्मरणसमये त्वच्चरणयो भ्रमन्मन्तक्ष्माभृत् घुमुघुमितसिन्धुप्रतिभटा प्रसन्ना कामाक्षी प्रसभमदरस्पन्दनकला भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसगमसौ तमेवादकर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदददपि कामाक्षि चरणो भवत्यास्तदे द्रोहं भगवति किमेवं वितनुते यदत्यन्तं तामद्यतयलसगतिर्वार्तस्वपि शिवे तदेतत्कामाक्षी प्रकृतिमृदुलं देवदयुगं किरीटैः सङ्गट्टं कथमिव सुरौगस्य सहते मुनीन्द्राणामास्ते मनसि च कथं शोचि निशिते मनोरङ्के मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्य प्रकरणं रणन्मञ्जीराते चरणयुगली नर्तकवधू परिष्कुर्वन्माता पशुपतिकपर्दं च विषये पराचामृत्पद्मं परमबणितीनां च मुकुटां भवाक्ये पातोदौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपातोज महिमा प्रसूनैः सम्पर्कादमरतरुणी कुन्तलभवैः अभीष्टानां दानादनिशमपि कामाक्षि नमतां स्वसङ्गात्कं केले प्रसवजनकत्वेन च शिवे स्थिता दत्ते वार्तां सुरभिरिति पादो गिरिसुखे महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् मुनिजजन मनोरत्नमनिशम् सरागस्योद्रेका सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुंकारं विषयलहरी शालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि ते
कृपाजाले पाले क्षणमहिषि कामाक्षिरभसान् गृहीत्वा रुन्धितास्तव पदयुगी पञ्जरपुटे दुनानां कामाक्षी स्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढ स्थितिनिगमने कुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तस्तव चरणसिद्धौषधमिदं रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवासवास्तव्याभ्यामतिततिथि मीराभ्यां न करुचा न देयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यं नलिनमृदुलाभ्यं गिरिसुते सुराघे राकेन्दो प्रतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या शमदनजनानां परिषथा मनोभृङ्गो मत्कापदकमलयुग्मे जननिधे प्रकामं कामाक्षि त्रिपुरारवामाक्षि रमतां शिवे संवित्पाशै शशिशकलचूडप्रति प्रियतमे शनैर्गत्या गत्या जितमदगजेन्द्रे सुरवरेभे गिरिसुते यतन्ते सन्तस्ते जननि चरणालहणयुगले सदा बद्धुं प्रमदकरियूतं दृढतरम् सूते मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रतयते सतां पातक्रन्ति शिथिलयति ते किं न कुरुते ब्रबन्ने गामार्या प्रणति परिपाति चरणयो मनीषां माहेन्द्रिय ककुभिवसदां कामपि दशां प्रदत्ते कामाक्ष्या चरणतरुणादित्यकिरण यदीये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं दत्ते परिमलवति सूक्ति नलिना पुरमाराराति पुरमजयदम्बस्तव शतै प्रसन्नायं यस्य त्वयि तुहिन शैलेन्द्रतनये पदं तत्कामाक्षी स्फुरतु तरसा कालसमये समायाते मातर् मम मनसि पादाब्जयुगली पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिभृडे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलं निदं यः कामाक्ष्या चरणनलिनस्तोत्रशतकं जपे नित्यं भक्त्या निखिलजगदाह्लादजनकं सविश्वेषां वन्द्या सकलकविलोकैकतिलक चिरं भुक्त्वा भोगन् परिणमति चित्रोपकलया पादारविन्दशतकं सम्पूर्णम्